रुचिरा द्वितीयो भागः सप्तम वर्गाय संस्कृत पाठ्यपुस्तकम् प्रवाचकः पाठकोपनाम राजीव नयनः नवमः पाठः अहमपि विद्यालयं गमिष्यामि। मालिनी प्रतिवेशिनीं प्रति गृजे मम पुत्रः मातुलगृहं प्रति प्रस्थितः काचिद् अन्यां कामपि महिला कार्यार्थं जानासि तर्हि प्रेषय गिरिजा। आं सखी अद्य प्रातः एव मम सहायिका स्वसुतायाः कृते कर्मार्थं पृच्छति स्म। श्वः प्रातः एव तया सह वार्तां करिष्यामि। अग्रिमदिने प्रातःकाले षट्वादने एव मालिन्याः गृहघण्टिका आगन्तारं कमपि सूचयति। मालिनी द्वारमुद्घाटयति, पश्यति यत् गिरिजायाः सेविकया दर्शनया सह एका अष्टवर्षदेशीय बालिका तिष्ठति। महोदये भवती कार्यार्थं गिरिजामहोदयां पृच्छति स्म, कृपया मम सुतायै अवसरं प्रदाय अनुगृह्णातु भवती। मालिनी परमेशा तु अल्पवयस्का प्रतीयते, किं कार्यं करिष्यत्येषा? अयं तु अस्याः अध्ययनस्य क्रीडनस्य च कालः। दर्शन एषा एकस्य गृहस्य सम्पूर्णकार्यं करोति स्म। सः परिवारः अधुना विदेशं प्रति प्रस्थितः। कार्याभावे अहमेतस्यै कार्यमेवान्वेषयामि स्म येन भवत्सदृशानां कार्यं प्रचलेत्, अस्मत्सदृशानां गृहसञ्चालनाय च धनस्य व्यवस्था भवेत्। मालिनी परमेतत्तु सर्वथा अनुचितं, किं न जानासि यत् शिक्षा तु सर्वेषां बालकानां सर्वासां बालिकानां च मौलिकः अधिकारः। दर्शन महोदये अस्मत्सदृशानां तु मौलिकाः अधिकाराः केवलं सोदरपूर्तिरेवास्ति। एतस्य व्यवस्थायै एव अहं सर्वस्मिन् दिने पञ्च षड् गृहाणां कार्यं करोमि। मम रुग्णः पतिः तु किञ्चिदपि कार्यं न करोति, अतः अहं मम पुत्री च मिलित्वा परिवारस्य भरणं पोषणं कुर्वः। अस्मिन् महार्घताकाले मूलभूतावश्यकतानां कृते एव धनं पर्याप्तं न भवति, तर्हि कथं विद्यालयशुल्कं गणवेशं पुस्तकान्यादीनि क्रेतुं धनम् आनयिष्यामि? अहो अज्ञानं भवत्याः, किं न जानासि यत् नवोत्तरद्विसहस्रतमे वर्षे सर्वकारेण सर्वेषां बालकानां सर्वासां बालानां कृते शिक्षायाः मौलिकाधिकारस्य घोषणा कृता। यदनुसारं षड्वर्षेभ्यः आरभ्य चतुर्दशवर्षपर्यन्तं सर्वे बालाः समीपस्थं सर्वकारीयं विद्यालयं प्राप्य न केवलं निःशुल्कं शिक्षामेव प्राप्स्यन्ति, अपि तु निःशुल्कं गणवेशं पुस्तकानि, पुस्तकस्यूतं, पादत्राणं, मध्याह्नभोजनं, छात्रवृत्तिम् इत्यादिकं सर्वमेव प्राप्स्यन्ति। अप्येवम् आश्चर्येण मालिनी पश्यति। आम् वस्तुतः एवमेव, दर्शना कृतार्थतां प्रकटयन्ति अनुगृहीतास्मि महोदये एतद्बोधनाय। अहम् अद्यैव अस्याः प्रवेशं समीपस्थे विद्यालये कारयिष्यामि। दर्शनायाः पुत्री उल्लासेन सह अहं विद्यालयं गमिष्यामि, अहमपि पठिष्यामि इत्युक्त्वा करतलवादनसहितं नृत्यति मालिनीं प्रति च कृतज्ञतां ज्ञापयति।
शब्दार्था प्रतिवेशिनी पड़ोसन प्रेषया भिजवा दो श्वः आने वाला कल गृह घंटिका घंटी अष्ट वर्ष देशीया लगभग 8 साल की क्षमा समर्थ भवत सदृशानाम आप जैसों का अस्मत सदृशानाम हम जैसों का स्वोदरपूर्तिरेव स्व उदरपूर्ति एव अपना पेट भरना ही मद्यपह शराब पीने वाला महार्घता काले महंगाई के समय में पादत्राणम जूते